प्रिय भैया बहनों, आज हम प्रातः स्मरण का अभ्यास करेंगे। चलिए हाथ जोड़ लीजिए, हाथ सामने रखिए ऐसे, और अपनी दृष्टि अपने हाथ की रेखाओं पर रखेंगे। कराग्रे वसते लक्ष्मी, कर मध्ये सरस्वती। कराग्रे वसते लक्ष्मी, कर मध्ये सरस्वती। करमूले तु गोविंद, प्रभाते कर दर्शनम। समुद्रवसने देवी, पर्वतस्तनमण्डले। विष्णुपत्नी नमस्तुभ्यं, पादस्पर्शमसमे। ब्रह्मा मुरारी त्रिपुरान्तकारी, भानु शशि भूमि सुतो बुधश्च। गुरुश्च शुक्रः शनिराहुकेत्वा, कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः, सनातनोऽप्यां सुरपिङ्गलश्च। सप्तस्वरा सप्तरसातलानि, कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलश्च, सप्त ऋषयो द्विपवनानि सप्त। भूरादिकृत्वा भुवनानि सप्त, कुर्वन्तु सर्वे मम सुप्रभातम्। पृथ्वी सगन्धा सरसास्थापा, स्पर्शी च वायुर्ज्वलनं च तेजा। नभसशब्दं महता सहैव, कुर्वन्तु सर्वे मम सुप्रभातम्। प्रातः स्मरणीये तद्यो विदित्वा अग्रतः पठेत्, स सम्यक् धर्मनिष्ठः स्यात्। संस्मृताखंड भारतः। भारत माता की जय।